భక్తులకు నమస్కారం. నేను మీ శ్రీ విద్యానంద శాస్త్రి, శ్రీ రుద్ర జ్యోతిషాలయం విశాఖపట్నం నుంచి మాట్లాడుతున్నాను. రేపటి రోజు అనగా జూన్ 29 శనివారం, అష్టమితో కూడుకున్నటువంటి శనివారం. దీనిని కాలాష్టమి అనేటటువంటి మహాపర్వదినముగా కొలుస్తారు. ఈ కాలాష్టమి ఎవరి కోసమండి అంటే, కాలాన్ని వశం చేసుకొని మనకి ఎదురయ్యేటటువంటి సమస్త సమస్యలు, కష్టాలు, బాధలు, రోగాలు ఒకటేంటి మన జీవనానికి ఆటంకపరిచేటటువంటి ప్రతి ఒక్క రుగ్మతని తొలగించగలిగినటువంటి శక్తి ఉన్నటువంటి కాళికామాత కాలభైరవుడికి రేపటి రోజు పూజ చేయాలి. यम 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 यक्षरूपं दश दिश वदनं भूमि कंपायमानं सं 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 संहारमूर्तिं शुभमकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं विकृतनखमुखं चोर्धरोमं करालं पं पं पुं पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम् रं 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 रक्तवर्णं कटिकटिकटितं तनं देशसन्ताकरालम् घं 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 घोररूपं गगगगगगतं गज्जरा घोरनादं कं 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 कालरूपं गगवगगजितं काज्वालितं कामदेहं दं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 पदन्तं ललललुलितादुरितजष्पाकरालं धूं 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 धूम्रवर्णां स्फुटविकृतमुखं वासुरं भीमरूपं रुं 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 रुण्डमालं रुद्रमयमुखं ताम्रनेत्रं विशालं नं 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 नग्नरूपं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं प्रलयपरिमित ब्रह्मरूपं स्वरूपं खं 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 खड्गहस्तं त्रिभुवननिलयं भास्करं भीमरूपं चं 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 चालयन्तं चलिचलिचलितं चालितं भूतचक्रं मम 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 मायकायं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खड्गभेद विषममृतमयं कालकालान्धकारं क्षिक् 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 क्षिप्रवेगं दह दह दहनं दीप्तसन्दीप्यमानं हुं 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 हा ओंकार शब्दं प्रकटित गहनं गर्जितं भूमिकम्पं बं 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 बाललीलं प्रणमत सततं भैरवं क्षेत्रपालम्. शं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मम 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 महान्तं कुलमकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनादं किलि किलि किलितं बालकेली प्रदानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धयोगं सकलगुणमुखं देवदेव प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यनादं सतत भयहरं पूर्वदेव। भगवत्स्वरूपं रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालम्। हं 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 हंसयानं हसितकलवरकं कलरवं मुक्तयोगाट्टहासं धं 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 धर्मरूपं शरमकुटं जटाबन्धबन्धाग्रस्तं टं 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 टङ्कारनादं त्रिदशललितं कामगर्वापहारं भ्रूं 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 भूतनादं प्रणमत सततं भैरवं क्षेत्रपालम्। ॐ ह्रां ह्रीं ह्रूं नमः पूर्वे। ॐ ह्रीं ह्रूं ह्रौं नमः आग्नेयाम्। ॐ ह्रीं श्रीं नमः दक्षिणे। ॐ ग्लूं ब्लं नग नग नमः नैऋत्ये। ॐ ह्रूं ह्रूं सं सः नमः पश्चिमे। ॐ रां रां नमः वायुव्ये। ॐ ब्रां ब्रं ब्रं मं फट् नमः ऐशान्ये। ॐ ग्लों ब्लं नमः ऊर्ध्वे। ॐ ग्रां ग्रां ग्रं नमः अधोदिशे। कपाली कुण्डली भीमा भैरवो भीमविक्रम व्यालोपवीत कवची शूल शूरा शिवप्रिया एतानि दश नामानि प्रातरुत्थाय पठेत् भैरवाह्याहतना स्यात् भयं क्वापि न जायते। ॐ ह्रां श्रीं दुं हुं फट् स्वाहा। ॐ नमो भगवते सकलभयोच्चाटनाय सर्वमन्त्र यंत्र तंत्र रक्षणाय अस्त्रभैरवाय साकिनी डाकिनी विदाय सर्वमंत्र परमंत्र परयंत्र विदाय अनावृष्टि विदाय सर्वदा नवब्रह्म राक्षस विदाय हूं परमंत्र परयंत्र परतंत्र भय विदाय नवनादाय सिद्धभैरवाय हुं फट् स्वाहा।